श्रीमद्भागवत महापुराणं तृतीयस्कन्धः अष्टमोऽध्यायः एटावद् अध्यायं ब्रह्मदेवर् तोन्रिनार्। मैत्रेय उवाच सत्सेवनीयो बत पूरुवंशो यल्लोकपालो भगवत्प्रधानः बभूविदेहाजितकीर्तिमालां पदे पदे नूतनयस्य भीक्ष्णम्। सोऽहं नृणां क्षुल्लसुखाय दुःखं महद्गतानां विरमाय तस्य प्रवर्तये भागवतं पुराणं यदाह साक्षात् भगवान् ऋषिभ्यः आसीनमुर्व्यां भगवन्तमाद्यं सङ्कर्षणं देवमकुण्ठसत्वं विवित्सवस्तत्त्वमतः परस्य कुमारमुख्या मुनयोऽन्वपृच्छन् स्वमेव धिष्ण्यं बहुमानयन्तं यं वासुदेवाभितमामनन्ति प्रत्यग्दृदाक्षाम्बुजकोशमीषत् उन्मीलयन्तं विबुधोदयाय स्वर्धुन्युदार्त्रैः स्वजटाकलापैः उपस्पृशन्तश्चरणोपदानं पद्मं यदर्चन्त्यहिराजकन्याः सप्रेम नानाबलिभिर्वरार्थाः मुहुर्गृणन्तो वचसानुराग स्खलत्पदेनास्य कृतानि तज्ञाः किरीटसाहस्रमणिप्रवेक प्रत्योदितोत्तामबलासहस्रं प्रोक्तं किलैतद्भगवत्तमेन निवृत्तिधर्माभिरताय तेन सनत्कुमाराय स चाह पृष्टः साङ्ख्यायनायाङ्गधृतव्रताय साङ्ख्यायनः पारमहंस्य मुख्यो विवक्ष्यमाणो भगवद्विभूतिः जगादसोऽस्मद्गुरवेऽन्विताय पराशरायात बृहस्पतेश्च प्रोवाच मह्यं स दयालुरुक्तो मुनिः पुलस्त्येन पुराणमाद्यं सोऽहं तवैतत् कथयामि वत्स श्रद्धालवे नित्यमनुव्रताय उदाप्लुतं विश्वमिदं तदासीत् यन्निद्रया मीलितदृङ्यमीलयत् अहीन्द्रदल्पे दिशयान एकः कृतक्षणस्वात्मरतौ निरीहः सोऽन्दशरीरेऽर्पितभूतसूक्ष्मः कालात्मिकां शक्तिमुदीरयानः उवास तस्मिन् सलिले पदे स्वे यथा नलो दारुणिरुद्धवीर्यः चतुर्युगाणां च सहस्रमप्सु स्वपन् स्वयोदीरितया स्वशक्त्या कालाज्ञया आसादितकर्मतन्त्रो लोकान् पीतान् ददृशे स्वदेहे तस्यार्थसूक्ष्माभिनिविष्टदृष्टेः अन्तर्गतोऽर्थो रजसा तनीयान् गुणेन कालानुगतेन विद्धः सुष्यंस्तदाभिद्यतनाभिदेशात् सपद्मघोषः सहसोदतिष्ठत् कालेन कर्म प्रतिबोधनेन स्वरोचिषा तत्सलिलं विशालं विद्योदयन्नर्ग इवात्मयोनिः तल्लोकपद्मं स उयेव विष्णुः
प्राविविशत्सर्वगुणावभासं तस्मिन् स्वयं वेदमयो विधाता स्वयंभुवं यं स्म वदन्ति सोऽभूत् तस्यां स चाम्बोरुहकर्णिकायाम् अवस्थितो लोकमपश्यमानः परिक्रमन् व्योम्नि विवृत्तनेत्रश्चत्वारि लेभे अनुदिशं मुखानि तस्मात् युगान्धश्वसनावघूर्न जलोर्मिचक्रात् सलिलाद्विरूढम् उपाश्रितः कञ्जमुलोकतत्त्वम् नात्मानमद्धा विदधाति तेवः क एष योऽस्थौ अहम् अब्जपृष्ठ एतत् कुतो वाब्जमनन्यदप्सु अस्ति ह्यदस्तादिह किञ्चनैतत् अधिष्ठितं यत्र सदानुभाव्यम् स इत्थमुद्वीक्ष्य तदब्जनाल नाडीभिरन्तर्जलमाविवेश नार्वागतस्तत्खरनाळनाळ नाभिं विचिन्वन् तदविन्दताजः तमस्य पारे विदुरात्मसर्गं विचिन्वतो भूत्सु महान् स्त्रीनेमिः यो देहभाजां भयमीरयानः परीक्षिणोति आयुरजस्य हेतिः ततो निवृत्तो अप्रतिलब्धकामः स्वधिष्ण्यमासाद्य पुनः स देवः शनैर्जितश्वासनिवृत्तचित्तो न्यषीदधारूढसमाधियोगः कालेन सोऽजः पुरुषायुषाभिः प्रवृत्तयोगेन विरूढबोधः स्वयं तदन्तर्हृदयेव भातम् अपश्यतापश्यत यन्न पूर्वं मृणालगौरायतशेषभोग पर्यङ्ग एकं पुरुषं शयानं फनादपत्रायुधमूर्धरत्नद्युपिर्हदध्वान्त युगान्ततो ये प्रेक्षां क्षिपन्तं हरितोपलाद्रेः सन्ध्याप्रनीवेरुरुक्ममूर्ध्नः रत्नो दधारौषधिसौमनस्य वनस्रजो वेणुभुजाङ्घ्रिभाङ्घ्रेः आयामतो विस्तरतस्वमान देहेन लोकत्रयसङ्ग्रहेण विचित्रदिव्याभरणांशुकानां कृतश्रियापाश्रितवेषदेहं पुंसां स्वकामाय विविक्तमार्गैः अभ्यर्चतां कामदुकाङ्घ्रिपद्मं प्रदर्शयन्तं कृपया न केन्तुमयूखभिन्नाङ्गुलिचारुपत्रं मुखेन लोकार्तिहरस्मितेन परिस्फुरत्कुण्डलमण्डितेन शोणायितेनाधरबिम्बपासा प्रत्यर्हयन्तं सुनसेन सुभ्रुवा कदम्बकिञ्जल्कपिशङ्गवाससा स्वलङ्कृतं मेखलया निदम्भे हारेण चानन्दधनेन वत्स श्रीवत्सवक्षस्थलवल्लभेन पराध्यकेयूरमणिप्रवेकपर्यस्तदोर्दण्ड सहस्रशाखम् अव्यक्तमूलं भुवनाङ्घ्रिपेन्द्र महीन्द्रभोगैरधिवीदवल्शम् चराचरौको भगवन्महीन्द्र महीन्द्रबन्धुं सलिलोपगूढं किरीटसाहस्रहिरण्यशृङ्गम् आविर्भवत्कौस्तुभरत्नगर्भं निवीतमाम्नाय मधुव्रतश्रिया
स्वकीर्तिमय्या वनमालया हरिं सूर्येन्दुवाय्वग्न्यगमं त्रिधामभिः परिक्रमत्प्रादनिकैर्दुरासदं तर्ह्येव तन्नाभिसरः सरोजम् आत्मानमम्बस्वशनं वियच्छ ददर्श देवो जगतो विधाता नातः परं लोकविसर्गदृष्टिः सकर्मबीजं रजसोपरक्तः प्रजासि सृक्षन्नियदेव दृष्ट्वा अस्तोद्विसर्गाभिमुखस्तमीड्यमव्यक्तवर्त्मन्यभिवेशितात्मा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे अष्टमोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। ॐ श्री गुरुभ्यो नमः। हरिः ॐ। श्रीकृष्णार्पणमस्तु।